वाक्यस्य अर्थनिरूपणे ईषत् क्लेशः अनुभूयते। अतः मूले यः विषयः उक्तः व्याख्यात्वेन तस्य विवरणं यावत् शक्यम् अहं प्रतिपादयिष्यामि। यतोहि अत्र भ्रान्तयः वर्तन्ते अनेकाः, अतः यावत् शक्यम् अहं मूलादेव पाठयितुम् इच्छामि। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओं नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। पूर्वं न्यग्भावना न्यग्भवनम् इति कारिकायाः अर्थः एवं अवस्थां पञ्चमीमाहुः इति कारिकायाश्च अर्थः उपरिष्टात् कश्चन दृष्टः। एतस्मिन् प्रसङ्गे अस्माभिः कौमुद्यां विद्यमानाः विषयाः अधीताः। नेरणौ यत्कर्म इति सूत्रस्य अर्थः ज्ञातः। कः विषयः? यः केवलधातुः अस्ति तस्मिन् धातौ यः प्रेरणाविषयः भवति, कर्तरि विद्यमानः व्यापारः, कर्मणि विद्यमानः व्यापारः, तयोः उभयोः प्रतिपादनत्वेन केवलधातुः ऋहधातुः, तस्य न्यग्भावना न्यग्भवनम् इति अर्थद्वयमपि भवति। तस्मिन् यदि न्यग्भावना निराकृता केवलं न्यग्भवनम् उच्यते तर्हि कर्मणि विद्यमानः व्यापारः उक्तः इति। तस्मात् कर्मणि विद्यमानव्यापारविवक्षितात् धातोः यदा निच् क्रियते तदा कर्तृगतव्यापारोऽपि उक्तः इति। तस्मात् पुनः कर्तृव्यापारः न निर्दिष्टः, कर्मणः व्यापारः एव निर्दिष्टः इति आत्मनेपदप्रत्ययाः क्रियन्ते इति अधीतम्। एतावत् स्पष्टम्? आम्। अत्र पञ्चमी अवस्था का इति पूर्वं शङ्का आसीत् खलु। अनन्तरम् आरभ्यते तद् अवस्था पञ्चमी नाम का इति चेत् अत्र वार्तिककारः किं वदति? वस्तुतः इदं सूत्रं नापेक्षते। किं? नेरणौ यत्कर्म इति सूत्रं नापेक्षते। तर्हि तेन सूत्रेण क्रियमाणं कार्यं कथं सिद्ध्यति? यथा आरोहयते इति आत्मनेपदत्वं साधनीयम्। अत्र आत्मनेपदं तु एतत् सूत्रं विना न सिद्ध्यति। कथं तर्हि सा अवस्था ज्ञेया इति चेत् ततः प्रागेव चतस्रः अवस्थाः कल्पिताः। काः? आदौ न्यग्भावना न्यग्भवनविशिष्टः केवल ऋहधातोः अर्थः, अनन्तरं न्यग्भवनार्थविशिष्टः ऋहधातुः, तदनन्तरं न्यग्भवनार्थविशिष्टात् ऋहधातोः निचि निष्पन्नं रूपम्, तदनन्तरं केवलं पुनः कर्मणि निजन्तस्य विवक्षायामपि न्यग्भवनम् एव विवक्षितः इति चतुर्थी अवस्था वर्तते। एवं स्पष्टमिदं? तस्य कर्मकर्तृ अवस्था इति व्यवहारः। तस्याः परम् एषा अवस्था वर्तते। का अवस्था? कर्मकर्तृभावं न वदन्ति, अपि तु तादृशी या अवस्था न्यग्भवनं यत्र निजन्ते विवक्षितं तत्र आत्मनेपदं क्रियते, आत्मनेपदादेशः क्रियते इति पञ्चमी अवस्था। अवगतं वा? कर्मकर्तृवस्था इति। एतावत् स्पष्टम्? पुनः वदामि। न्यग्भावना न्यग्भवनं रुहौ शुद्धौ प्रतीयते। न्यग्भावना आरोहन्ति हस्तिनं हस्तिपकाः। तत्र न्यग्भावना न्यग्भवनम् उभयं वर्तते।
तत्र न्यग्भावनं व्यापारः अस्माभिः निष्कासितः, केवलं न्यग्भवनम् उच्यते। नाम कर्मणि विद्यमानः व्यापारः एव विवक्षितः इति द्वितीयावस्था। अवगतम् इदम्? आम् आम् अस्ति आरोहति इति द्वितीयम्। इति चिन्त्यताम्। वस्तुतः तथा वाक्यप्रयोगः अस्ति न वा इति विषयः अपरः, परन्तु कल्पितः। एवम् अस्ति, आरोहते वा आरुह्यते वा, कर्मकर्तृ न भवति, अतः आरोहति हस्ति इति भवतु, आरोहति इति भवतु। यतोहि एषः कर्तृस्थभावकः इति कृत्वा अत्र कर्मवद्भावः न भवति इति हेतोः आरोहति हस्ति इति द्वितीया अवस्था सिद्धा। एकनिमिषम्। अत्र अस्मिन् वाक्ये आरोहति हस्ति इत्यत्र आरोहति आरोहति हस्ति किल? अत्र कर्म न भवति किल? कर्म एव कर्ता अस्ति। अस्तु, अतः सः अकर्मकः भवति। सः एव प्रश्नः अस्ति। अस्तु अस्तु इति अवस्थाद्वयम् अवगतं खलु सर्वैः? तृतीया अवस्था का? निजन्तस्य न्यग्भावना। नाम केवलं न्यग्भवनं यः अस्ति ऋहधातोः अर्थः, तस्मात् निच् कृतः, तर्हि पुनः न्यग्भावना न्यग्भवनम् उभयमपि आगतम्। स्पष्टम्? चतुर्थी अवस्था का? तस्मिन् न्यन्ते अपि न्यग्भवनमेव विवक्ष्यते। नाम कर्मगतव्यापारः एव तत्र उद्दिष्टः। अस्तु, तस्मात् हस्ति आरुह्यते वा इति भवितुम् अर्हति, परन्तु सा अवस्था न प्रदर्श्यते कुत्रापि। अतः एव तत्र कर्मकर्तृ अवस्था इति चिन्त्यताम्। कर्मकर्तृ अवस्था। अथवा न्यग्भवनं केवलं कर्मकर्तृ अवस्था वा इति अनन्तरं विचारयामः। यथा ऋहधातौ केवल प्रयोगे न्यग्भवनं विवक्षितं, तथा न्यन्त प्रयोगेपि न्यग्भवनं विवक्षितम् इति चतुर्थी अवस्था। तामेव अवस्थां पञ्चमीम् आहुः न्यन्ते कर्मकर्तरि। अधुना तस्याः एव वार्तिककारः किं वदति? कर्मकर्तृभावः क्रियतां, तत्र कर्मकर्तरि किं निष्पन्नम्? आरुह्यते इति निष्पन्नम्, अथवा आरोह्यते इति वा किञ्चित् निष्पन्नम् इति वार्तिककारः वदति। स्पष्टम्? अवगच्छन्ति न वा सर्वे? तत्तु चतुर्थी अवस्था वर्तते। का अवस्था? कर्मणि विद्यमानः व्यापारः विवक्षितः केवलं न्यन्तावस्थायामपि। पंचमी तस्मात् अधुना सूत्रस्य उदाहरणं निष्पादनीयं खलु। कर्मकर्ता चेत् किं भवति? कर्मवद्भावः भवति। परन्तु नेरणौ इति सूत्रस्य अवस्था का? कर्मकर्तृभावः नास्ति, आत्मनेपदविधानं वर्तते। सा अवस्था पञ्चमी। अवगतम्? अवगतं वा न वा? सा अवस्था नेरणौ इति सूत्रस्य उदाहरणत्वेन भवति इति पूर्वं याः अवस्थाः कल्पिताः चतस्रः, ताः एतस्याः अवस्थायाः किं प्राग्विद्यमानाः। वस्तुतः किं विवक्षितं? तत्रापि कर्मणः कर्तृत्वमेव विवक्षितं, परन्तु कर्मवद् भावः नेष्टः, तत्र आत्मनेपदप्रत्ययः इष्टः, अतः एतत् सूत्रम् आरब्धम् इति। परन्तु तत् कर्मकर्तृभावः एव सः। अवगतम्? अस्तु, अवगतं। नाम सिद्ध उदाहरणं स्पष्टमस्ति।
प्रायः प्रयोगाः इतोपि द्रष्टव्याः भवेत्। आरोहयति हस्ति इति इत्येव हयते आरोहयते आरोहयते हस्ति। तत्तु पञ्चमी खलु, पञ्चमी पञ्चमी अवस्था अवस्था। आरोहयते चतुर्थी अवस्था का इति अत्र पृथक् वाक्यं न प्रदर्शयति। आम्, किन्तु तत् कर्मणि कर्मणः व्यापारः धातुना विवक्षितः इत्येव उच्यते। आम्, तर्हि तत् कर्मकर्तरि भवति खलु। कर्मकर्तरिप्रयोगः। कर्मकर्तरि चेत् कर्मवद्भावः प्राप्तः, परन्तु अनेन आत्मनेपदं विधीयते। स्पष्टम्? यतोहि कर्मवद्भावे कृते यक् प्रत्ययः अन्यत् अन्यानि यानि कार्याणि उक्तानि तानि सर्वाण्यपि प्राप्नुवन्ति, तानि नेष्टानि अत्र। स्पष्टमिदम्? ईदृशाः प्रयोगाः संस्कृते विपुलाः किं नाम प्रान्तीयभाषासु दृश्यन्ते एव, किन्तु संस्कृत भाषायामपि विपुलाः इमे प्रयोगाः। तत्तु एतावता मया तु तावानपि भागः नाधीतः संस्कृतस्य वाङ्मये। यावान् अधीतः अथवा श्रुतः तत्र तु न दृष्टाः अधिकतया। स्युः बहुत्र, परन्तु तादृशाः अस्माभिः एतावता न दृष्टाः वा। यतोहि सर्वविधमपि किं काव्ये विद्यमानं काव्यमपि किं भवति, छन्दोधीनं भवति। व्याकरणापेक्षया छन्दसः महत्त्वं भवति काव्येषु। गद्यकाव्यानि यानि सन्ति, गद्यकाव्यानि पठामः यदि, तर्हि तादृशस्य भावस्य कथं संस्कृते प्रकट्यते इति शक्येत कदाचित् द्रष्टुं गद्यकाव्यानाम् अध्ययनेन। यतोहि तत्र तु नियमाः छन्दसः नियमाः न भवन्ति इति कृत्वा ईषत् तेषां स्वातन्त्र्यं भवति किञ्चित् प्रकटीकर्तुम् आत्मनः। तादृशेषु अस्माभिः, अथवा यथा नाटकं भवति, दृश्यकाव्यं, तेषु अपि सम्भाषणं यत्र सम्भवति तत्र च भाणमपि एतेषु दशसु रूपकेषु अन्यतमं वर्तते भाण रूपक इति। तेषु अपि वयं प्राप्तुं शक्नुमः तादृशान् प्रयोगान्। प्रायः एतावता तु मया न लक्षिताः, न अधीताः, अतः न लक्षिताः। अग्रे एतां किं हेलाराजस्य व्याख्यां पश्यामः। शुद्धे केवले निजरहिते इत्यर्थः। आरोहन्ति हस्तिनं हस्तिपकाः इत्यत्र न्यग्भवन्तं न्यग्भावयन्ति, न्यग्भवनं न्यग्भावनम् एतदुभयं। न्यग्भवन्तं न्यग्भावयन्ति नाम यः अवनतः भवति हस्ति तम् इतोपि एते हस्तिपकाः तथा कुर्वन्ति, न्यग्भावयन्ति, अवनमयन्ति। अवगतं वा? अवनमयति। अस्तु। हस्तिनि कश्चन व्यापारः, हस्तिपके कश्चन व्यापारः, हस्तिनि विद्यमानः व्यापारः न्यग्भवनम् अवनमनम्। हस्तिपके विद्यमानः व्यापारः अपि अवनमनं नाम ल्युडन्ते उभयत्रापि निजन्तात् कृते अपि भेदः न दृश्यते। अवनमयन्ति हस्तिपकाः। अत्र च धात्वर्थमात्रप्रदर्शने तात्पर्यम्। विकरणप्रत्ययाद्युपादानं तु नान्तरीयकम्। एतत्तु पूर्वम् अधीतम्। नान्यथा प्रयोगार्हः प्रदर्शकः शब्दः लभ्यते इति आरोहयते हस्ति स्वयमेव इत्यस्यैव धातोः अयमर्थः प्रदर्शितो भवति। अत्र आरोहते हस्ति, आरोहति, आरोहन्ति, केवलं धातोः अर्थमात्र प्रदर्शनं विवक्षितम्। विकरणप्रत्ययादीनां तु प्रदर्शने तथा तस्याम् अवस्थायां विकरणप्रत्ययं प्रदर्श्य अर्थः पृथक् कर्तुम् असम्भवः इति हेतोः
केवलं धातोः अर्थः अत्र प्रदर्श्यते भेदेन। प्रयोगार्ह प्रदर्शकः शब्दः न लभ्यते, अन्यथा तत् प्रयोगार्ह प्रदर्शकः नाम एतस्य अर्थस्य बोधनाय शब्दः कश्चन न लभ्यते इति पूर्वमुक्तं खलु। अतः सः अर्थः अत्र अस्ति इति ज्ञायते, परन्तु तद् बोधकस्य शब्दस्य प्रयोगः न दृश्यते इति। एकक्षणम्। आरोहन्ति हस्तिनं हस्तिपकाः इत्यत्र किम् अत्र न्यग्भावनं न्यग्भवनं न्यग्भवनस्य बोधनाय प्रयोगाः न लभ्यन्ते इति वा तादृशाः न दृश्यन्ते इति आरोहयते हस्ति स्वयमेव इत्यस्यैव धातोः अयमर्थः प्रदर्शितः। एवं च कृत्वा एकेन शब्देन धातुना ऋह इत्येकः एव धातुः तत्रैव न्यग्भावना न्यग्भवनम् इति उभयमपि शुद्धे ऋह धातौ प्रदर्श्यते, निजन्ते प्रदर्श्यते। स्पष्टम्? अवगतम्? आम् आम्। यथा स्थित प्रकृत्यर्थनिष्ठे प्रयोजकव्यापारे अन्वाख्यायते तदा न्यग्भावनिष्ठ अपरप्रयोजकव्यापार प्रतीतिप्रसङ्गात् प्रकृतवैगुण्यं स्यात्। तेन ऋहिधात्वर्थसङ्कोचलभ्यं मध्ये अवस्थान्तरं प्रकृत्यर्थत्वेन निचः आश्रीयते हस्तिव्यापारमात्ररूपम्। तत्पर्यन्तं पर्यन्ते अपूर्वत्वशङ्कापरिहाराय दर्शितम्। किं वदति? ऋहधातुः यः वर्तते सः प्रयोजकव्यापारः आरोह रोहि इति निजन्तस्यापि प्रयोजकव्यापारः केवल ऋहधातोः अपि प्रयोजकव्यापारः अस्ति, परन्तु न्यग्भावना न्यग्भवनम् इति न्यग्भावनिष्ठ अपरप्रयोजकव्यापारप्रतीतिः कुत्र यत्र केवल ऋहधातुरस्ति तत्रापि निजन्तः अस्ति तत्रापि तत्र प्रकृतवैगुण्यं स्यात्। तेन ऋहिधात्वर्थसङ्कोचलभ्यं मध्ये अवस्थान्तरं ऋहधातोः न्यग्भावना न्यग्भवनम् इति अर्थद्वयं वर्तते। यदा केवलं न्यग्भवनम् उद्दिष्टं तदापि धातुः स एव ऋहधातुरेव, अन्यः कश्चन नूतनः धातुर्नास्ति। अवगतं वा न वा? आम् आम्। ऋह इति धातुः यः वर्तते सः एकः एव न्यग्भावना न्यग्भवनमिति व्यापारद्वयं बोधयति। अनन्तरं ऋहधातुरेव केवलं न्यग्भवनमपि अर्थं बोधयति। प्रकृतिः समाना, प्रकृते वैगुण्यं नास्ति, नाम भेदः नास्ति। तस्मात् तदर्थबोधकात् ऋहधातोः यः मध्ये या अवस्था अस्ति तस्मात् निज् विधीयते। अवगतम्? आम्। दीपा भवती अवगतवती न वा? किञ्चिदिव किमपि नास्ति। पूर्वं यथा अस्माभिः अधीतं पश्यति इति वा अन्यत् यत्किञ्चित् तत्र धातोः अर्थद्वयं भवति। एकः कर्तरि विद्यमानः, एकः कर्मणि विद्यमानः व्यापारः। कर्मणि विद्यमानव्यापारः एव फलत्वेन उच्यते, फलानुकूलव्यापारः इति उच्यते। तदनन्तरं सः एकः एव धातुः यदा व्यापारद्वयमपि बोधयति तदा सकर्मकत्वेन उच्यते, तदा धातोः अर्थः सम्पूर्णः। यदा द्वितीयावस्था आगता तदा तु धातुः स एव, रूपे भेदः नास्ति, परन्तु अर्थे भेदः अस्ति। केवलं कर्मणि विद्यमानः व्यापारः तत्र विवक्षितः, तदा सः अकर्मकः सम्पन्नः। अवगतम् अधुना? तदवगतम्। स एव अर्थः। तस्मात् तादृशः यः धातुः अस्ति केवल कर्मव्यापारबोधकः, तस्मात् धातोः निज् विधीयते। तावदेव।
तदधुना वदति निवृत्तप्रेषणादित्यादिना नाम एतत् सर्वं तत्पर्यन्ते अपूर्वत्वशङ्कापरिहाराय एतावत् पर्यन्तं यदुक्तं तत् कदाचित् पूर्वं न श्रुतम् इति काचित् शङ्का स्यात् तस्य परिहाराय वदति निवृत्तप्रेषणादित्यादिना ततः तन्निष्ठे प्रयोजकव्यापारे प्राग अवस्था उपचयकारिणि निजुत्पादितः केवलरुहितुल्यार्थतां सम्पादयति ततः तन्निष्ठे प्रयोजकव्यापारे निवृत्तप्रेषणात् निवृत्तप्रेषणात् धातोः इति पूर्वम् अधीतं खलु एतद् अधुना नास्ति वा अत्र अस्ति निवृत्तप्रेषणात् धातोः प्राकृते अर्थे निजुच्यते इति अन्तिमा पङ्क्तिरस्ति खलु तदत्र विवृणोति निवृत्तप्रेषणं नाम यः धातुः ऋः धातुः तत्र प्रेषणं निवृत्तं नाम कर्तृगतव्यापारः कर्तृगतव्यापारः अविवक्षितः अथवा अनुक्तः तस्मात् केवल कर्मगतव्यापारबोधकात् धातोः निजुत्पादितः इति तेन केवलरुहितुल्यार्थतां सम्पादयति एतेन किं सम्पन्नं ऋह इति धातोः न्यग्भावना न्यग्भवनम् इति अर्थद्वयं यथा अर्थः यः अर्थः तथैव निज निष्पन्नः निज निष्पादनेन सम्पन्नः यः रोहि इति धातुः तस्यापि स्पष्टम् निज करणानन्तरं अपि स एव अर्थः कः अर्थः यः केवल ऋह धातोः अर्थः आसीत् पूर्वम् आरोहन्ति हस्तिनं हस्तिपकाः इत्यत्र ऋह धातोः यः अर्थः स एव आरोहयन्ति इत्यत्र ऋह धातोः निजन्तरोहि इत्यस्यापि इति वदति किन्तु सम्प्रति तत्र अकर्मकत्वं वर्तते किल धातोः अकर्मकत्वं न एतावता अकर्मकविषयः नारब्धः अत्र केवलं निज् निष्पादनपर्यन्तं केवल शुद्धधातोः निजन्तस्य च समानार्थकत्वमस्ति इति प्रतिपादनम् एतावता निवृत्तप्रेषणादित्यारभ्य अस्तु किन्तु प्रयोगे तु तत्र अकर्मक धातुः तदा अकर्मकः भवति वा न वा अन्ततो गत्वा यदा पुनः निजन्तस्य धातोः अपि कर्मगतव्यापारार्थबोधकत्वं तदा तु अकर्मकत्वम् अस्तु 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 न्यग्भावना न्यग्भवनं न्यन्तेऽपि प्रतिपद्यते इति आरुह्यते हस्ति स्वयमेव अधुना आरुह्यते इति प्रदर्शितम् आरुह्यते इति कर्मवद् भावं कृत्वा तथा वाक्यं प्रदर्शयति परन्तु अत्र तथा अशक्यमित्येव भासते आरोहयन्ति हस्तिनं हस्तिपकाः इत्युदाहरणद्वयम् अत्र एकेन प्रयोजकव्यापारः निच् प्रकृत्यर्थरूपः दर्शितः आरुह्यते इति कर्मकर्तृभावः आरोहति इत्येव चिन्त्यताम् तत्र कर्मकर्तृभावः यदा ऋह धातोः केवलं न्यग्भवनमर्थः सा प्रकृतिः अस्ति कस्य आरोहयन्ति इत्यत्र निजन्तस्य प्रकृतिर्वर्तते ऋह धातुः अवगतं न वा स च नान्यथा शक्यदर्शनः इति यगात्मने पदे कर्मवद्भावात् प्राप्ते नान्तरीयकतया उपाते तद्बोधनाय नान्यथा शक्यदर्शनः कथं यगात्मनेपदं विहाय नाम यकम् आत्मनेपदं विहाय सः कर्मवद्भावः दर्शयितुम् अशक्यः इति कृत्वा तथा प्रदर्शितः इति वदति द्वितीयेन निजर्थः हस्तिपकव्यापारः प्रदर्शितः स च प्रयोज्यव्यापारपृष्ठपातित्वेन शक्यदर्शनः इति रुहिरुपात्तः एवं आरोहयति इत्यत्र प्रयोजकगतव्यापारः प्रयोज्यव्यापारश्च प्रदर्शितः अतः तत्र नास्ति क्लेशः प्रत्ययाद्युपादानं तु नान्तरीयकतया पूर्ववत् तदेताः चतस्रः अवस्थाः ततः ऊर्ध्वम् आत्मनेपदस्वरूपः भागः दृश्यते इत्येवं चतस्रः अवस्थाः
कदाचित् तत्र अर्थबोधनाय अवस्थाः किम् आत्मनेपदयगादिभिः प्रदर्श्यन्ते परन्तु तथा प्रयोगाः कदाचित् न दृश्यन्तेऽपि अवगतम् एताः चतस्रः अवस्थाः अस्माभिः पञ्चमीम् अवस्थां प्रापयितुं कल्पिताः इति सम्यक् स्मर्तव्यम् यद्यपि प्रथमा अवस्था तृतीया अवस्था या वर्तते तयोस्तु अवस्थयोः नास्ति क्लेशः अनुभवेपि एवं प्रयोगेपि आरोहन्ति हस्तिनं हस्तिपकाः इति वा आरोहयन्ति हस्तिनं हस्तिपकाः इति वा उभयोः अपि प्रयोगाः दृश्यन्ते उभयथा परन्तु आरोहयन्ति इति प्रयोगाः याः दृश्यन्ते तत्र यद्यपि अर्थः प्रेरणार्थकत्वेन स्यात् परन्तु अत्र या अवस्था प्रदर्शिता तस्याम् अवस्थायां तु प्रेरणार्थकत्वं नास्ति केवलर्हधातोः यः अर्थः स एव अतः एताः अवस्थाः कल्पिताः इति एतदर्थमेव उच्यन्ते अवगतमिदम् एतच्च कर्मकर्तृवस्थामन्तरेण अशक्यमिति पूर्वावस्थासङ्कोचलभ्या साश्रीयते तदाह अवस्थां पञ्चमीमित्यादि एषा अवस्था कर्मकर्तृवस्थान्तरेण अन्तरेण इति योगे अत्र द्वितीया नाम विना कर्मकर्तृ अवस्थां विना एतद् बोधयितुम् अशक्यम् इति कृत्वा पञ्चमीम् अवस्थामाहुः इति वदति तदेवं कर्मकर्तृत्वात् आरोहयते इत्यात्मनेपदे सिद्धे नेरणौ इत्यत्र कर्मकर्तृत्वात् सिद्धमिति चेत् यक्चिनोर्निवृत्त्यर्थं वचनम् इति वार्तिककारेण उक्तम् अत्र पञ्चमी अवस्था उक्ता आरोहयते हस्ति इति केन सिद्धा नेरणौ यत्कर्म इति सूत्रेण सिद्धा अत्र तु कर्मवद्भावेनैव साधयितुं शक्यं किमर्थम् एतत् सूत्रम् इति आशङ्क्य समाधानं वदति वार्तिककारः किम् कर्मकर्तृत्वात् सिद्धमिति चेत् यक्चिनोः निवृत्त्यर्थं वचनं कर्मकर्तृभावः क्रियते चेत् कर्मवद्भावः नाम कर्मकर्तृभावः नाम कर्मणः कर्तृत्वविवक्षायामपि कर्मवत् प्रक्रिया भवति तदा किं भवति यक् अपि भवति चिन् अपि भवति चिन् लुङ्लकारे भवति यक् सार्वधातुकेषु परेषु भवति एतद् उभयं प्राप्नोति तयोः उभयोः निवृत्तये एतत् सूत्रम् आरब्धम् इति वार्तिककारेण उक्तम् तत्र नवायक्षिणोः प्रतिषेधात् इत्यादिना कर्मवद्भावेन एव अत्र आत्मनेपदमिति सिद्धान्तितम् अनन्तरं किं वदति वार्तिककारः यक्षिणोः प्रतिषेधात् यक् चिन् एतयोः उभयोः प्राप्तिः अतः तद्बाधनार्थं सूत्रमारब्धम् इति खलु अधुना वदामः यक्षिणोः प्रतिषेधः कर्तव्यः निजन्तस्थले इति वदामः तदा तु आत्मनेपदं सिद्धमेव तदर्थं सूत्रस्य अपेक्षा नास्ति इति सिद्धान्तितम् एवं तर्हि अन्यत्र क्वचित् दोषः कुत्र एतावत् अवगतं सर्वैः नवा यक्षिणोः प्रतिषेधः तदपि वार्तिकमेव अस्मिन् सूत्रे एतत्तु प्रथमाध्याये तृतीयभागः नाम नेरणौ यत् कर्म इति सूत्रमेव अथवा कर्मवत् कर्मणा प्रविभक्तिः नेरणौ यत् कर्म इति सूत्रम् इति चिन्तयामि 67 सूत्रम् इति पुस्तके कदा प्रतिषिध्यते यक् चिन् 67 नेरणौ यत् कर्म इत्येव सूत्रम् किमिति कदा प्रतिषेधः कदा यदा निजन्तस्य प्रयोगे निजरहिते कर्म एव कर्ता दृश्यते निजन्तप्रयोगे निजरहिते यः कर्म पूर्वं सूत्रम् अधीतं खलु नेरणौ इति सूत्रं स एव अर्थः तस्यामेव अवस्थायां कर्मवद्भावः एव भवति तर्हि किमर्थं सूत्रमिदम् इति शङ्का
तदा कर्मवद्भावे अन्यान्यपि कार्याणि प्राप्तानि तेषां वारणाय केवलम् आत्मनेपदसाधनाय एतत् सूत्रमिति समाधानम्। तर्हि किं पुनः वदति वार्तिककारः, यानि कार्याणि प्राप्तानि तेषां प्रतिषेधं कुर्मः, केवलम् आत्मनेपदमेव इष्टमिति वदामः, तेन सूत्रस्य अपेक्षा न भवति इति वदति। स्पष्टम्? हा, तर्हि एतावतापि न सिद्धं, सूत्रम् अपेक्षते इति अधुना प्रतिपादयति। कथं? गणयति गणः स्वयमेव इत्यत्र तु आत्मनेपदनिवृत्त्यर्थं नियमार्थतया नेरणु इति सूत्रं वार्तिककारेण स्थापितम् भवतु। तर्हि एतावता निरूपितं कर्मवद्भावेनैव सिद्धम् आत्मनेपदम्, अतः सूत्रमिदं नापेक्षते इति चेत्, अन्यत्र यत्र प्रत्युदाहरणानि युक्तानि गणयति गणः स्वयमेव इति एतत् काशिकायाम् अस्माभिः पठितं। गणयति इति निजन्ते, एष सर्वदा निजन्तः, तादृशस्य प्रयोगे यः कर्म वर्तते तस्य कर्तृत्वविवक्षायां कर्मवद्भाव अङ्गीकारे, सूत्रस्य अभावे कर्मवद्भावेनैव अभीष्टे सिद्धे अत्रापि किं स्यात्? आत्मनेपदं स्यात्। गणयते गणः स्वयमेव इति स्यात्। तद्वारणार्थं नियमार्थम् इदं सूत्रम् अपेक्षते। किं तत् सूत्रं? नेरणो यत् कर्म इति सूत्रं। स्पष्टम्? आम्, एतत् स्पष्टं। तत्र कर्मवद्भावः तु निवृत्त तेषां विकार्य निर्वर्त्य कर्मणः खलु, एतत्तु प्राप्यकर्मणः। तर्हि अत्र कर्मवद्भावः तदपि तत्तु सूत्रेणोक्तं, कुत्रापि अन्यत्रापि न प्रतिपादितम्। अस्माभिः कथं तद् ज्ञातं? कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रेणैव सिद्धे इदं सूत्रं किमर्थम् आरब्धम् इति चेत्, कर्तृस्थभावकानां कर्तृस्थक्रियाणाम् इति समाधानं व्याख्यातृभिः उक्तम्। आम्, तर्हि सूत्रस्य निरासने अस्ति, सूत्रस्य अपेक्षा वर्तते। न, अत्र निरासस्य कारणं वदति किल, कर्मवद्भावः प्रयोक्तव्यः इति, तत्तु अत्र सङ्गच्छते खलु। न, वाक्तिक अनन्तरमेव अस्ति, पश्यतु। न्यग्भवनं च विक्लित्तिवत् कर्मस्थमिति रुहिः कर्मस्थक्रियः वाक्यकारस्य। अवगतम्? कर्मस्थक्रिया वाक्यकारस्य नाम वार्तिककारस्य अभिप्रायः एवं, यथा विक्लित्तिः कर्मस्थक्रियः वर्तते तथा रुहिः अपि कर्मस्थक्रियः इति वार्तिककारस्य अभिप्रायः, तेन कर्मवद्भावविषयः इति। स्पष्टम्? अवगतं न वा? अत्र कर्मस्थक्रिया कथम् इति, तत्तु कर्तृस्थक्रिया खलु। तत् सत्यं, परन्तु वार्तिककारः एवं चिन्तयति, किमिति? रुहिः अपि कर्मस्थक्रियः इति। कर्मस्थक्रिया नाम का? कर्मणि एव स्पन्दनं, नाम अधुना हस्ति या वर्तते, हस्ति यः अस्ति, यग्भवनमेव स्पन्दनमिति। तस्मिन्नेव कश्चन, यथा पादयोः हस्तयोः, हस्तौ न भवतः खलु, अतः पादानामेव कश्चन व्यापारः क्रियते, सः व्यापारः कर्मणि दृश्यते इति कृत्वा। अवगतं न वा? अतः वाक्यकारस्य अभिप्रायः सः वर्तते। स्पष्टमिदम्? एतावता एताभ्यां कारिकाभ्यां किं प्रतिपादितं? यः केवल ऋहधातुः, तस्मात् न्यग्भावना न्यग्भवनमिति अर्थद्वयं बोध्यते। तत्र यदा न्यग्भवनम् अर्थः विवक्षितः, एतत् सर्वं किमर्थम् आरब्धं नाम नेरणौ यत् कर्म इति सूत्रस्य उदाहरणं यत् सिद्धं, तत्र अवस्थाः बोध्यन्ते, चतस्रः अवस्थाः। काः ताः?
शुद्धः धातुः तस्य कर्तृव्यापारः कर्मणः व्यापारः इति एका अवस्था केवलं कर्मणः व्यापारः इति द्वितीया अवस्था नाम कर्मणि व्यापारः यः अस्ति तद्बोधकधातोः निच् कृते निष्पन्नः यः अर्थः सः पुनः प्रेरक प्रेर्य इति ञग्भावना ञग्भवनम् इति तत्र तृतीया अवस्था तस्यैव पुनः कर्मणि व्यापारस्य बोधकत्वेन चतुर्थी अवस्था इति एवं चतस्रः अवस्थाः बोधिताः तदनन्तरं पञ्चमी अवस्था वर्तते तस्माद् आत्मनेपदविधानम् इति अत्र कर्मवद्भावेनैव सिद्धमिति वार्तिककारस्य अभिप्रायः परन्तु सूत्रमिदम् अपेक्षते इति अनन्तरं साधितम् अन्यत्र क्वचित् दोषः न स्यात् इति एतावता आभ्यां कारिकाभ्यां निरूपितः भागः अस्माभिः अधीतः अनन्तरं दृश्यते च धातूनां प्रकृत्यन्तन्यन्तानां केषाञ्चित् समानः अर्थः इत्यत्र दृष्टान्तमाह इति आरभ्य पुनः श्वः पठिष्यामः।